दृष्ट्यै नमः। ॐ ककुप्न्यै नमः। ॐ कम्बुग्रीवायै नमः। ॐ सुजगनायै नमः। ॐ रक्तपाण्यै नमः। ॐ मनोरमायै नमः। ॐ पद्मिन्यै नमः। ॐ मन्दगमनायै नमः। ॐ चतुर्दष्ट्रायै नमः। ॐ चतुर्भुजायै नमः। ॐ शुभरेखायै नमः। ॐ विलासभ्रुवै नमः। ॐ भद्रविधाय नमः। ॐ वेष्णे नमः। ॐ रजतसहस्रजाय नमः। ॐ स्वाख्याकार्य वराय नमः। ॐ नित्याय नमः। ॐ गुरुभ्ये नमः। ॐ व्योमचारिणे नमः। ॐ योगक्षेमवहाय नमः। ॐ सर्वसुलभाय नमः। ॐ इच्छाक्रियात्मकाय नमः। ॐ करुणाग्रास मुख्ये नमः। ॐ कमलक्ष्ये नमः। ॐ शशिप्रभाय नमः। ॐ कल्याणदायिने नमः। ॐ कल्याय नमः। ॐ कलिकल्मषनाशिने नमः। ॐ प्रज्ञापरिमिताय नमः।